दयाकर सभापते तव तु बिल्वपत्रादिभिः समर्च्य पदपङ्कजम् सुलभमेव कैवल्यदम् कदाहमभवम् धियो विषयलम्पटोऽज्ञः कथम् चिदम्बर महानटम् हृदि विचिन्तये सन्ततम् न चास्मि कुशलस्मृतौ स्मृतिपुराणकाव्येषु वा कलासु विविधासु वा परिचितोऽस्मकम् नैव भोः कथम् नु मयि भूभुजाम् भवतु हर्षपूरस्वतः चिदम्बर महानटम् हृदि विचिन्तये त्वामहम् नटेशसुरपूजितम् तव तु कुञ्चिताङ्घ्रिम् जनाः विचिन्त्य सकलेप्सितम् समुपयन्ति भक्ता न किम् कथम् नु विषयोन्मुखः शिवकपर्दिनम् सन्ततम् चिदम्बर महानटम् हृदि विचिन्तये त्वामहम् सदाशिव भवान् स्मृतः क्षणिकतोऽपि सर्वार्तिः विना समयदेशकालः भाग्यहीनस्त्वयम् त्वदीय परिचिन्तन रहित नष्टजन्मा सदा चिदम्बर महानटम् हृदि विचिन्तये त्वामहम् त्वमेव जनको मम त्वमसि मे प्रसूरुन्मनाः त्वमेव सुहृदुत्तमः त्वमसि सूनुराधादयः भवन्तमगजाधिप त्रिदश सार्वभौमत्वकम् चिदम्बर महानटम् हृदि विचिन्तये सन्ततम् मृकण्डुतनयम् पुरा शमनपाश सम्पीडितम् यदीय पदपङ्कजम् शरणमेवावापस्वकम् निहत्य यमुनाग्रजम् शिततमत्रिशूलेन तम् चिदम्बर महानटम् हृदि विचिन्तये त्वामहम् उमासखचिदात्मकम् तव तु दिव्यरूपम् विभो हृदन्तरनिविष्टमप् अहमपारयन्वीक्षितुम् मुधैव विचरन् बहिर्व्यपनयंश्च कालम् कदा चिदम्बर महानटम् हृदि विचिन्तये त्वामहम् विमृश्य मयि किल्बिषान् अवधुनोत्ययम् नार्हति प्रकाममतिदुष्टधीः मम पदाब्जयोः संश्रयम् इति क्षिपसि चेत् प्रभो कमुपयामि भीतस्त्वतः. இந்து சமய அறநிலையத்துறை.